अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। बांकीपुर दतिया मांजलपुर विधानसभासनेभ्यः उपनिर्वाचनार्थं सुरक्षाव्यवस्थाक्रमे अद्य प्रातः 7:00 समाचर्येत मतदानम्। ऑगस्ट मासस्य 3. दिनाङ्के तावत् उद्घोषयिष्यन्ते परिणामाः। बर्नाला इत्यत्र स्वच्छताकर्मचारिणः आलक्ष्य दुरापादितं गतं दण्डप्रहरणं विरुध्य अद्य पंजाब पिधानपरा अस्ति घोषणा। विभिन्नैः कर्मचारिसङ्घैः अथ व्यापारमण्डलैः प्रदत्तं पिधानाय समर्थनं। तावत् आपत्कालिक्यः सेवाः सामान्यरूपेण प्रचालयिष्यन्ते। ओडिशा राज्ये जलौघस्थितिः गंभीरा। चतुर्णां जनानां मृत्युः अथ 4 लक्षतः अपि अधिकं जनाः दुष्प्रभाविताः। छत्तीसगढ़ राज्ये अतिवृष्टिकारणात् जनजीवनम् अस्तव्यस्तमस्ति आलक्ष्यमाणम्। पाकिस्तानस्य अवैध नियन्त्रणस्थिते कश्मीरप्रदेशे पाकिस्तानसुरक्षाबलानां हिंसककार्याचरणं। मृतकानां प्रदर्शनकारिणां संख्या समेध्य 40तः अपि अधिका संवृत्ता। संयुक्तराष्ट्रमानवाधिकारकार्यालयेन अभिव्यक्ता तावत् गहना चिन्ता। राष्ट्रमण्डलक्रीडाक्रमे भारतेन पैरा एथलेटिक्स इत्यत्र रचितः इतिहासः। पुरुषाणां 100 मीटर मिते धावनस्पर्धाक्रमे भारतेन विजितं स्वर्ण रजत पदकद्वयम्। मुरली श्रीशंकरः अपि लॉन्ग जंप इति कूर्दनस्पर्धायां जितवान् रजतपदकम्। अद्य प्रभृति पवित्रस्य श्रावणमासस्य शुभारम्भः। देशे मन्दिरेषु गुञ्जायमानः अस्ति शङ्करजयघोषः। जनैः भगवतः शङ्करस्य विधीयमानः अस्ति जलाभिषेकः। तावत् प्रथमे दिने अर्चनार्थं देवघरस्थिते ऐतिहासिके वैद्यनाथमन्दिरे श्रद्धालूनां प्रभूता संख्या अस्ति अवलोक्यमाना। साम्प्रतं वार्ताः विस्तृतीकृताः। बिहार राज्यस्य राजधान्यां पटनानगर्यां बांकीपुर विधानसभासनाय उपनिर्वाचनम् अद्य समाचरितं स्यात्। तत्र प्रायः 79,000 लक्ष मतदातारः 25 प्रत्याशिनां राजनीतिकं भाग्यनिर्णयं करिष्यन्ति। मतदानार्थं तत्र 22,400 मतदानकेन्द्राणि स्थापितानि सन्ति। मतदानस्य अनन्तरम् ऑगस्ट मासस्य 3. दिनाङ्के पटनानगरस्थे AN कॉलेज इत्यत्र तावत् मतगणना समाचरिष्यते। बर्नाला इत्यत्र स्वच्छता कर्मचारिणः आलक्ष्य दुरापादितम् अभवत् तावत् दण्डप्रहरणं। तद्विरुध्य अद्य पंजाब पिधानपरा घोषणा जाता अस्ति। तत्र विभिन्नैः कर्मचारिसङ्घैः अथ व्यापारमण्डलैः पिधानाय समर्थनं प्रदीयमानमस्ति। संघस्य नेतारः राज्ये शान्तिपूर्णरीत्या पिधानाय जनानां समर्थनं निवेदितवन्तः सन्ति। तावत् तैः स्पष्टम् उक्तमस्ति यत् पिधानकाले आपत्कालिक्यः सेवाः सामान्यरूपेण नूनं प्रचालयिष्यन्ते, येन सामान्यजनाः तावत् आवश्यकसुविधाः प्राप्नुवन्तु। बस्तरस्थलस्य समृद्धजनजातीयसंस्कृत्यै अथ परम्पराभ्यः अद्य राष्ट्रपतिभवने विशेषसम्माननं प्रदास्यते। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य छत्तीसगढ़राज्यस्य बस्तरस्थलात् सम्प्राप्तं प्रतिनिधिमण्डलं सम्मिलेत्। अत्र मुख्यमन्त्रिणः विष्णुदेवसायस्य नेतृत्वे बस्तरपण्डुम् इत्यतः 100 विजेतारः अथ सपादैक-100 मांझी चालकी इत्येतेन सम्बद्धाः प्रतिनिधयः राष्ट्रपतिभवनं प्राप्नुयुः, यत्र राष्ट्रपतिवर्या तैः समं भोजनम् अपि स्वीकुर्यात्। अत्र प्रतिनिधिमण्डले परगना मांझी चालकी समाजप्रमुखाः, जनजातीय युवकलाकाराः, पद्मश्रीति सम्मानेन समलङ्कृताः जनाः सम्मिलिताः सन्ति। अवधेयास्पदमस्ति यत् मुख्यमंत्री विष्णुदेवसायः उक्तवान् यत् एतत् सम्माननं छत्तीसगढ़ राज्यस्य गौरवपूर्ण जनजातीय रिक्थस्य
सम्माननमस्ति इति। तत्रैव उपमुख्यमंत्री विजय शर्मा उक्तवान् यत् परिवर्तमानं बस्तरस्थलं शांति विकास शिक्षा पर्यटन सांस्कृतिक चेतनानाम् अभिनवम् अभिज्ञानं प्राप्नोति इति। लोकसभायाः प्रावृत्कालिकसत्रस्य अष्टमे दिने नाम ह्यः सदनगतं कार्यजातं मिश्रप्रकृतिकं सिद्धम्। लोकसभायाम् आदिनं सत्यपि कोलाहलमये परिदृश्ये ऐषमः लोकपरीक्षा संशोधनविधेयकम् अभ्युपगतं जातम्। विधेयकस्य अभ्युपगमनस्य अनन्तरं सदनस्य कार्यजातम् अद्य प्रातःकालिकम् 11 वादनं यावत् स्थगितम् अभवत्। तावत् ह्यः अपराह्णे 3 वादने यदा सदनगतं कार्यजातं पुनरपि समारब्धं तदा केन्द्रीयमन्त्री जितेन्द्र सिंहः राहुल गान्धी वक्तव्यमात्रं भृशं निन्दितवान्। तेन उक्तं यत् अस्माकं प्रशासनं सर्वदा छात्रहिताय एव कार्यं विहितवत् इति। कि हमारे हायर एजुकेशन के अवसरों में 30% बढ़ोतरी करने का ये काम इस सरकार ने किया है। We have increased the number of universities from 760 to 1,293. I am not saying anything without evidence. The number of higher education institutions has been increased from 51,534 to 64,896. इसी सरकार ने ट्राइबल्स के लिए एकलव्य विद्यालय भी बनाए और इसी सरकार ने नेशनल एजुकेशन पॉलिसी 2020 लाई, which is a game changer. लोक परीक्षा संशोधन विधेयकस्य विषये विपक्षनेता राहुल गान्धी प्रायः 50 मिनट् इत्येतत् कालं भाषणम् अकरोत्। असौ अवदत् यत् समग्रं प्रकरणं छात्ररोषाय एव न प्रत्युत तदीयभावख्यापनाय ज्ञेयमिति। तावत् तेन चर्चाक्रमे लोकपरीक्षा संशोधन विधेयकस्य विषये न किमपि स्पष्टतः उक्तम्। वस्तुतः स्वभाषणक्रमे राहुल गान्धी बहुशः असंसदीय शब्दान् प्रयुक्तवान्। संसदीय कार्यमन्त्री किरण रिजिजू इत्यसौ एतदालक्ष्य 7 वारं तं रोद्धुम् आयासितवान् अपि अथ सम्बद्ध नियमम् अपि तं स्मारितवान्। तेन उक्तं यत् विपक्षनेता क्षमां याचेत। लोकसभाध्यक्षः ओम बिरला इत्यसौ अपि तं बहुवारं साक्षात् न्यकृतवान्। रक्षामन्त्रिणः राजनाथसिंहस्य अनुरोधेन राहुल गान्धी प्रयुक्ताः शब्दाः तावत् संसदीय कार्यजात विवरणपरकात् अभिलेखात् निष्कासितः जातः। राज्यसभया ह्यः राष्ट्रगौरवापमान निवारण संशोधन विधेयकम् ऐषमः ध्वनिमतेन पारितम्। एतेन हि विधेयकेन राष्ट्रगीतस्य वन्दे मातरम् इत्यस्य अपमानः तद्गानसमये वा उत्पादितः विघ्नः साम्प्रतं दण्डनीयः भविष्यति। एवम् अपराधे विहिते सति 3 वर्षावधिकः कारावासः, दण्डः अथवा द्वयमपि प्रावधानरूपेण निर्दिष्टमस्ति। वस्तुतः एतत् संशोधनम् 1979 वर्षे निर्मिते सम्बद्धे विधौ परिवर्तनं करोति। तावत् चर्चाक्रमे उत्तरं ख्यापयन् गृहराज्यमन्त्री नित्यानन्द राय इत्यसौ अवदत् यत् वन्दे मातरं स्वातन्त्र्यसङ्ग्रामे प्रेरणास्रोतस्त्वम् अभजत, अतः एतस्य सम्माननं सविशेषं रक्षणीयमिति। कुछ 1-2 लोगों को पता नहीं वंदे मातरम से क्यों विरोध है, साथ ही साथ कांग्रेस को वंदे मातरम से खासकर क्यों विरोध है। महोदय, यह संशोधन विधेयक केवल एक विधायी संशोधन नहीं, यह भारत की आत्मा, राष्ट्रीय चेतना, सांस्कृतिक विरासत और स्वतंत्रता संग्राम के आदर्शों के प्रति हम सबकी प्रतिबद्धता है। रक्षामंत्री राजनाथ सिंहः लखनऊ स्थिते कमाण्ड् इत्याख्ये चिकित्सालये सैन्यचिकित्साविभागस्य आभासीयम् उद्घाटनं विहितवान्। एष विभागः देशस्य प्रथमः विशिष्टः सैन्यचिकित्साकेन्द्रितः शैक्षणिकपरिचालनविभागः स्यात्। अत्र युवचिकित्सकाः युद्धक्षेत्रचिकित्सायाः उन्नतप्रशिक्षणम् अवाप्नुयुः। एतेन सैन्यचिकित्साक्षेत्रे नूतनावकाशाः सृष्टाः भवेयुः। एवं भारतस्य चिकित्सागता वैश्विकी प्रतिष्ठा अपि संवृद्धा स्यात् इति सबलम् अनुमीयमानम्। कमांड हॉस्पिटल लखनऊ में डेडिकेटेड रूप से एक डिपार्टमेंट ऑफ मिलिट्री मेडिसिन की स्थापना हो रही है। मुझे बताया गया कि देश में इस प्रकार का यह पहला डिपार्टमेंट स्थापित हो रहा है, जो कि अपने आप में हम सब के लिए एक हर्ष का विषय है।
ये हमारे जवानों के प्रति हमारी कमिटमेंट का और उनकी हेल्थ सिक्योरिटी के प्रति हमारे दूरदर्शी दृष्टिकोण का भी यह प्रतीक है। साथियों, यह डिपार्टमेंट लखनऊ की पहचान में एक और नया डायमेंशन जोड़ने जा रहा है। प्रशासनेन लोकसभायां गतदिने जन्ममृत्युपञ्जीकरणसम्बद्धे विधिपरके नियमे संशोधनप्रावधानयुतं विधेयकम् उपस्थापितं। केन्द्रीय गृहराज्यमन्त्री नित्यानंद रायः सदने विपक्षस्य कोलाहलक्रमे अशमः जन्ममृत्युपञ्जीकरणसंशोधनविधेयकं प्रस्तुतवान्। ध्येयमस्ति यत् नातिचिरमेव केन्द्रीयमन्त्रिमण्डलेन एतद् विधेयकं स्वीकृतमासीत्। एतस्य विधेयकस्य उद्देश्यं जन्ममृत्युपञ्जीकरणाधिनियमे संशोधनमस्ति, येन विलम्बेन क्रियमाणानां पञ्जीकरणपरकाणां प्रावधानानां कठोरतया अनुपालनं भवेत्। देशे सर्वत्र परीक्षायाः प्रागेव प्रश्नपत्र प्रकटीकरण प्रकरणे अथा नियुक्तिगत भ्रष्टाचार विषये च राजनीतिः तीव्रा लक्ष्यते। झारखंड राज्ये अपि प्रतियोगी परीक्षासु कथित भ्रष्टाचार प्रकरणे प्रशासनं विपक्षस्य लक्ष्ये अस्ति। तत्र तावत् छात्राः पारदर्श नियुक्ति प्रक्रियायाः आग्रहं कुर्वन्तः आलक्ष्यमाणाः। राष्ट्रीय राजधान्यां नवदिल्ल्यां श्री विश्वप्रसन्नतीर्थस्वामिनः 39तमस्य चातुर्मास्यव्रतस्य शुभारम्भः ह्यः अभवत्। वसन्तकुञ्जस्थिते उडुपी स्थितस्य श्रीपेजावर अधोक्षज मठस्य एकांशस्य श्रीवेदव्यासगुरुकुलं श्रीकृष्णधाम इत्येतस्य विशेषायोजनपरस्य चातुर्मास्य व्रतस्य उद्घाटनं केन्द्रीय शिक्षा मंत्री प्रह्लाद जोशी इत्यसौ विहितवान्। इतः पूर्वं वेदव्यासगुरुकुलम् इत्येतत् पक्षतः भव्यशोभायात्रा अनुष्ठिता। आध्यात्मिकम् अनुष्ठानमेतत् सेप्टेम्बर् मासस्य 29 दिनाङ्कं यावत् प्रचलिष्यति इति अवधेयास्पदम्। ओडिशा राज्ये जलौघस्थितिः गंभीरा। चतुर्णां जनानां मृत्युः तत्र संसूच्यमानः अस्ति। अथ 4 लक्षतः अपि अधिकं जनाः तत्र दुष्प्रभाविताः अपि। छत्तीसगढ़ राज्ये अपि अतिवृष्टिकारणात् जनजीवनं सर्वथा अस्तव्यस्तम् आलक्ष्यमाणम्। पाकिस्तानस्य अवैधनियन्त्रणस्थिते कश्मीरप्रदेशे पाकिस्तानसुरक्षाबलैः कृते हिंसककार्याचरणे मृतकानां प्रदर्शनकारिणां संख्या समेध्य 40तः अपि अधिका संवृत्ता। संयुक्तराष्ट्रमानवाधिकारकार्यालयेन तावत् एतदालक्ष्य गहना चिन्ता स्वकीया अभिव्यक्ता अस्ति। अद्य प्रभृति पवित्रस्य श्रावणमासस्य शुभारम्भः जातः। देशे मन्दिरेषु गुञ्जायमानः अस्ति तावत् शङ्करजयघोषः। जनैः भगवतः शङ्करस्य जलाभिषेकः अपि सश्रद्धं विधीयमानः अस्ति। तावत् प्रथमे दिने अर्चनार्थं देवघरस्थिते ऐतिहासिके वैद्यनाथमन्दिरे श्रद्धालूनां प्रभूता संख्या अवलोक्यमाना अस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।